ସୂର୍ଯ୍ୟାୟ ନମଃ। ବନ୍ଧୁଗଣ, ରବିବାର ସୂର୍ଯ୍ୟଦେବଙ୍କୁ ସମର୍ପିତ ଅଟେ, ତେଣୁ ଆଜି ସୂର୍ଯ୍ୟଦେବଙ୍କର ଏହି ମନ୍ତ୍ର ଜପ କଲେ ମାନସିକ ଶାନ୍ତି ମିଳିଥାଏ ଏବଂ ଜ୍ଞାନ ବୃଦ୍ଧି ହୁଏ। ଶରୀରରେ ବଳ ଏବଂ ଧୈର୍ଯ୍ୟର ବୃଦ୍ଧି ହୋଇଥାଏ, ବୁଦ୍ଧି ତୀବ୍ର ହୁଏ ଏବଂ ଆର୍ଥିକ ସମସ୍ୟା ଦୂର ହୋଇଥାଏ। ସବୁ କ୍ଷେତ୍ରରେ ସଫଳତା ପ୍ରାପ୍ତି ହୁଏ, ସମସ୍ତ ମନସ୍କାମନା ପୂର୍ଣ୍ଣ ହୁଏ, କୁଣ୍ଡଳୀରେ ଥିବା ସମସ୍ତ ଦୋଷ ଦୂର ହୋଇଥାଏ। ତେଣୁ ବନ୍ଧୁଗଣ, ଆସନ୍ତୁ ସୂର୍ଯ୍ୟଦେବଙ୍କର ଏହି ମନ୍ତ୍ରକୁ 108 ଥର ଶ୍ରବଣ କରିବା। ତାହା ପୂର୍ବରୁ ସନାତନ ଧର୍ମ ସହିତ ଯୋଡ଼ି ହୋଇ ରହିବା ପାଇଁ ଲିସା ମହାନ୍ତି ମୋଟିଭେସନାଲ ଲାଇଫ୍ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଭିଡ଼ିଓକୁ ଗୋଟିଏ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଏବଂ କମେଣ୍ଟରେ ଓಂ ସୂର୍ଯ୍ୟାୟ ନମଃ ନିଶ୍ଚୟ ଲେଖନ୍ତୁ। ଓಂ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓಂ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓಂ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓಂ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ ସହସ୍ରକିରଣାୟ ଦିନେଶାୟ ଦିନଜନପ୍ରିୟାୟ ସମ୍ଭବେ ଅଦିତିଦେବାୟ ଅଗ୍ନୟେ ଆଦିତ୍ୟାୟ ନମଃ। ଓଁ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ। सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः। ॐ सहस्रकिरणाय दिनेशाय दिनजनप्रियाय शम्भवे। अदितिदेवाय अग्नये आदित्याय नमः।